हरिः ओम् अधप्रथमस्कन्दे पञ्चमोऽध्यायः सोतो उवाच अद तं सुगमासीनः उपासीनं बृहस्रवाः देवर्षिः प्राह वीणापाणिः स्मयन्निव नारदो वाच भगव भवदः कच्चिदात्मना परितुष्यति शारीरः आत्मा मानस एव वा जिज्ञासिदम् सुसम्पन्नम् अपि ते महदद्भुतम् कृतवान् भारतम् यस्त्वम् सर्वार्थपरिभृंहितम् जिज्ञासिदमधीतं च यथ्यद्ब्रह्म सनातनम् अदा विशोच यस्यात्मानम् अहृदार्थ इव प्रभो व्यासोवाच अस्त्येव मे सर्वमिथं त्वयोक्तं तदा विनात्मा परितुष्यदे मे पृच्छामहे त्वामात्मभवात्मभूतम् स वै भवान् वेद समस्तगुह्यम् उपासितो यत्पुरुषः पुराणः परावरेशो मनसैव विश्वम् सृज्यत्यवथ्यन्ति गुणैरसङ्गः त्वम् पर्यटन्नर्कैव त्रिलोकी मन्दशरो वायुरुवात्मसाक्षी परावरे ब्रह्मनि धर्मदो वृदैः स्नानद स्नादस्य मे न्यूनमलम् विचक्ष्व नारथोवाच भवधानुनितप्रायम् यशो भगवतोमलम् येनैवासो न तुष्येथ मन्ये तद्धर्शनम् किलम् यदा धर्मादयश्चार्था मुनिवर्यानुकीर्तिताः न तदा वासुदेवस्य महिमा हिनुवर्णितः नयद्वचश्चित्रपदम् हरेर्यशो जगत्पवित्रम् प्रगृणीदगर्हि तत्त्वायसं तीर्थमुशन्ति मानसा न यत्र हंसा निरमन्त्युशिक्षयाः तद्वाक् विसर्गो जनदागविप्लवो यस्मिन् प्रतिश्लोकमवत्तवत्यभि नामान्यनन्दस्य यशोऽघिदानियत् शृण्वन्ति गायन्ति गृह्णन्ति साधवः नैष्कर्म्यमप्यच्युतभावववर्जितम् न शोभते ज्ञानमलम् निरञ्जनम् कुतः पुनः शश्वतभत्रमीश्वरे न चार्पिदम् कर्म यदभ्यकारणम् अदो महो महाभागभवानमोगदृक् उरुग्रमस्याखिलबन्धमुक्तये समाधिनानु स्मर विचेष्टितम् तदोऽ यत् विवक्षतः पृथक् दृशत् न कुत्रचित् क्वापि मतिः लभेदवादाहदनौरिवास्पतम् जुगुप्सितम् धर्मकृदनुशासद स्वभावरक्तस्य महान् व्यतिक्रमः यद्वाक्यदो धर्म इदीदरस्थितो न मन्यदेतस्य निवारणम् जनः विचक्षणेऽस्य अर्हा अर्हति वेतितुम् विभो अनन्धभारस्य निवृत्तिदः सुखम् प्रवर्तमानस्य गुणैरनात्मनः तदो भवान् दर्शय चेष्टितम् विभोः त्यक्त्वा स्वधर्मम् चरणाम्भुजम् हरे भजन्न भक्वोदपदे तदोद यदि यत्र क्व भावष्य किम् को वा आप्तो भजदाम् स्वधर्मतः तस्यैव हेदो प्रयदेद कोविदो न लप्यदे यत् भ्रमदाम्बुपर्यतः तल्लप्यदे दुःखवदन्यदः सुखम् कालेन सर्वत्र गभीर कबीररम्हसा न वै जनो जादु कदञ्चना व्रजेत् मुकुन्दसेभ्यन्यवदङ्गसंश्रुतिम् स्मरन् मुकुन्दाङ्ग्रि उपगूहनम् पुनः विहादमित्येन रसग्रहो यतः इदम् हि विश्वम् भगवान् निवेधरो यदो जगस्ताननिरोधसम्भवाः तत्ति स्वयम् वेद भवाम् तदापि वै प्रादेशमात्रं भवद प्रदर्शितम् त्वमात्मनाम् आत्मनम् वैह्यमोगदृक् परस्य पुंसः परमात्मनः कलाम् अजम् प्रजादम् जगदशिवाय तत् हि वा स्विष्टस्य सुक्तस्य च बुद्धिदत्तयोः अविच्छुधे अव्युच्छुधोऽर्थः कविभिर्निरूपितो यदुत्तमश्लोकगुणानुवर्णनम् अहम् पुरादीदभवे भवम् मुने दास्यास्तु कस्याश्च न वेधवादिना निरोपितो बालक एव योकिना शुशूषणे प्रावृषि निर्विविक्षता ే మయ్య భేదాకిల చాపలేర్ పగే దాందే తృద్రీడని క్రీడనకేను వర్థిని చక్రుక్రభాయ్యత్య వితుల్యదర్శనా శుశ్రూషమానే మునోల్ఫాషిణ వచ్చిష్ట నోదిదోజ సకృస్తమపుస్తల్పిష एवम् प्रवृत्तस्य विशुद्धचेतसः तद्धर्म एवात्मरुचिः तत्रान्वहम् कृष्ण कदा प्रघायताम् अनुग्रहेण शृण्वम् मनोहराः ताः श्रद्धया मेनुपदम् विशृण्वतः प्रियश्रवस्यङ्गममा भवत् तस्मिन् तस्मिंस्तधा लब्धरुचेर्महामने प्रियश्रवस्य स्खलितामधिर्मम ययाहमेदत् सदसत्स्वमायया पश्ये मयि ब्रह्मनि कल्पितम् परे इत्थम् शरत्प्रावृषिगावृतो हरेः विशुन्वथो मेनु सवं यशोमलम् सङ्गीर्त्यमानम् मुनिभिर्महात्मभिः भक्तिप्रवृत्तात्मरजस्तमो बह मेनुरक्तस्य प्रश्रिधस्य हदेन सह श्रद्धदानस्य बालस्य दान्दस्यानुचरस्य च ज्ञानम् गुह्यतमम् यत् यत् साक्षात् भगवदोदितम् अन्वोचन् गमिष्यन्तः कृपया दीनवत्सलाः येनैवाहम् भगवतः वासुदेवस्य वेदसः मायानुभावमवितम् येन गच्छन्ति तत्पदम् एतत्संसूचितम् ब्रह्मम् तापत्रयचिकित्सितम् यदीश्वरे भगवति कर्म ब्रह्म निभावितम् आमयो यश्च बोधानाम् जायते येन सुवृद तदेव ह्यामयम् द्रव्यम् न पुनादिचिकित्सितम् एवम् नृणाम् क्रियायोगा सर्वे संश्रतिहेदवः त एवात्मविनाशाय कल्पन्दे कल्पिता परे यदत्र क्रियते कर्म भगवत्परितोषणम् ज्ञानम् तदीनम् हि तदीनम् हि भक्तियोगः समन्वितम् कुर्वाना यत्र कर्माणि भगवत् सकृत् गृणन्ति गुणनामानि कृष्णस्यानुस्मरन्ति च नमो भगवदे तुभ्यम् वासुदेवाय धीमहि प्रध्युम्नाय निरुद्धाय नमः च इति मूर्त्यभिधानेन मन्द्रमूर्तिममूर्तिकम् यजते यज्ञपुरुषं स सम्यग्दर्शन पुमान् इमम् स्वनिगमम् ब्रह्मन् अवेत्यमदनुष्ठितम् अदान्मे ज्ञानमैश्वर्यम् स्वस्मिन् भावं च केशवः त्वमप्यदप्रसृतविश्रुतम् विभो समाप्यदेयेन देयेन विदाम्भुत्सितम् आख्याहि दुःखैर्मुहुरर्तिदात्मना सङ्क्लेशनिर्वाणमुषन्दिनान्यता इति श्रीमद्भागवते महापुराणे प्रथमस्कन्दे व्यासनारदसंवादे पञ्चमोऽध्यायः श्रीहरे नमः श्री नमः श्री नमः సర్వ గోవిందనామ సంకీర్తనం గోవింద గోవింద సద్గురుమహారాజకి జై